श्रीत्रिपुरसुन्दर्यष्टकम् कदम्बवनचारिणी मुनिकदम्बकादम्बिनी नितम्बजितभोधरा सुरनि सुन्दरीमाश्रये कदम्बवनवासिनी कनकवल्लकीधारिणी महार्हमणिहारिणी मुखसमुल्लसद्वारुणिं दया त्रिलोचनकुटुम्बिनी त्रिपुरसुन्दरीमाश्रये कदम्बवनशालया कुचभरोलसन्मालया कुचोपमितशैलया गुरुकृपाल लीलया कवचिता वयं लीलया कदम्बवनमध्यगा कनकमण्डलोपस्थिता षडम्बुरुहवासिनी सततसिद्धसौ सुन्दरीमाश्रये कुचाञ्चितविपञ्चिका कुटिलकुन्तलालङ्कृता कुशेशयनिवासिनी कुटिल माता मतङ्गमुनिकन्यका मधुरभाषिणीमाश्रये स्मरेत् प्रथमपुष्पिणीं रुधिरबिन्दुनीलाम्बरां ग्रहीतमधुपात्रिकां मदविघूर्णने त्रिपुरसुन्दरीमाश्रये सकुङ्कुमविलेपना अलकचुम्बिकस्तूरिका स क्षणा सशरचाप जपाकुसुमभासुरा जपविधौ स्मराम्यम्बिका पुरन्दरपुरन्ध्रिका चिकुरबन्धसैरन्ध्रिका पितामहपतिव्रता पटुपटी सुरवधूटिका चेटिका भजामि भुवनाम्बिका सुरवधूटिका चेटिका इति श्रीमश्शङ्कराचार्यविरचित श्रीत्रिपुरसुन्दर्यष्टकस्तोत्रं सम्पूर्णम्